हरि ओं। नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमां यथा त्वच्चरणाम्भोजे रदिस्यादनपायिनी। ॐ नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः। श्रीशुक उवाच। अथ सर्वगुणोपेतः कालः परमशोभनः अर्ह्येवाजनजन्मक्षं शान्तच्छग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठपुरग्रामव्रजाकरा नद्यः प्रसन्नसलिला ह्रदा जलरुहश्रियः द्विजालिकुलसंनादस्तबगावनराजयः ववौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्त्वसमिन्धत मनांस्यासन् प्रसन्नानि साधूनामसुरद्रुहां जायमाने जने तस्मिन्नेदुर्दुन्दुभयो दिवि जगुः किन्नरगन्धर्वास्तुष्टुवुः सिद्धचारणाः विद्याधर्यश्च न नृतुरप्सरोभिः समं ददा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरम् निशीधे तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद्यथा प्राच्यां दिशीन्दुरिव पुष्कलः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्हवैडूर्यकिरीटकुण्डलत्युषा परिष्वक्तसहस्रकुन्दलम् उद्दामकाञ्जं गदकङ्कणादिभिर्विरोचमानं वसुदेवायच्छत सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। सविस्मयोद्भुल्लविलोचनो हरिं सुतं विलोक्यानगदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युधमाप्लुतो गवाम् अधैनमस्तौदवधार्यपूरुषं परं नदाङ्गः कृदधीः कृदाञ्जलिः स्वरोचिषा भारतसूतिकागृहं विरोचयन्तं गदभिः प्रभाववित्। वसुदेव उवाच। विदितोऽसि भवान् साक्षात् पुरुषः प्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनु त्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे अधेमे विकृता भावास्तथा ते विकृतैः सह नानावीर्याः पृथग्भूता विराजं जनयन्तिः सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगदा इव प्रागेव विद्यमानत्वान्न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैर्ग्राहैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरं न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निति व्यवस्यते स्वव्यतिरेकतो बुधः विनानुवादं न च तन्मनीषितं सम्यग्यतस्त्यक्तमुपाददत्पुमान् त्वत्तोऽस्य जन्मस्थिति संयमान् विभो वदन्त्यनीहादगुणादविक्रियात् त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्वं त्रिलोकस्थितये स्वमायया
बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषुर्गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियूथपैर्निर्व्यूह्यमानानिह निक्ष्यसे चमूः अयं त्वसभ्यस्तव जन्मनौ गृहे श्रुत्वाग्रजांस्ते न्यवधीत्सुरेश्वर स तेऽवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युदायुधः। श्रीशुक उवाच अधैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता। देवक्युवाच रूपं यद् तद् प्राहुर्व्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद्विष्णुरध्यात्मदीपः। रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षाद्विष्णुरध्यात्मदीपः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्त्यव्यक्तं कालवेगेन याते भवानेकः शिक्ष्यते शेषसंज्ञः। योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टते येन विश्वं निमेषादिर्वत्सरान्तो महीयांस्तं त्वेषानं क्षेमधाम प्रपद्ये। मर्त्यो मृत्युव्यालभीदः पलायन् लोकान् सर्वान् निर्भयं नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्तश्चेदे मृत्युरस्मादपैति। स त्वं घोरादुग्रसेनात्मजान्नस्त्राहि त्रस्तान् भृत्य वित्रासहासि। रूपं चेदं पौरुषं ध्यानधिक्ष्ण्यं मा प्रत्यक्षं मांसदृशां कृषिष्टाः। जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवद्धेतोः कंसादहमधीरधीः। उपसंहर विश्वात्मन्नदो रूपमलौकिकं शङ्खचक्रगदापद्मश्रियाजुष्टं चतुर्भुजं। विश्वं यदेतत्स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान्। बिभर्ति सोऽयं मम गर्भगो भूदहो नृलोकस्य विडम्बनं हि ततः। श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूः पृश्निः स्वायम्भुवे सति तदायं सुतपा नाम प्रजापतिरकल्मषः। युवां वै ब्रह्मणादिष्टो प्रजासर्गे यदा ततः सन्नियम्येद्रियग्रामं ते पाधे परमं तपः। वर्षवादा तव हिमघर्मकालगुणाननु सहमानो श्वासरोधविनिर्धूतमनोमलौ शीर्णपर्णानिलाहाराबुपशान्तेन चेदसा मत्तः कामानभीत्सन्दौ मदाराधनमीहतुः। एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः। एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः। तदा वां परितुष्टोऽहममुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः। प्रादुरासं वरदराड युवयोः कामदित्सया प्रियतां वर
अजूष्टग्राम्यविषयावनपत्यौ च दम्पती न वव्राधे पवर्गं मे मोहितौ मम मायया। गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् भुञ्जाधां युवां प्राप्तमनोरथौ। अदृष्ट्वान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुदो वामभवं वृष्णिगर्भ इति श्रुतः। तयोर्वां पुनरेवाहमदित्यामास कश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः। तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाधवां जातो भूयस्तयोरेव सत्यं मे व्याकृतं सति। एतद्वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते। युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत् चिन्तयन्तौ कृतस्नेहौ यास्येधे मद्गतिं परां। श्रीशुक उवाच इत्युक्त्वासीद्धरिस्तूष्णीं भगवानात्ममायया पित्रोः सम्पश्यतोः सद्यो बभूव प्राकृतः शिशुः। ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादाय ससूतिकागृहात् यदा बहिर्गन्तुमियेष तर्ह्यजा या योगमाया जनिनन्दजायया। सर्वत्र देवी नाम संकीर्तनं जय जय महादेवी। तया हृदप्रत्यय सर्ववृत्तिषु द्वास्थेषु पौरेष्वभिशायितेष्वथ द्वारस्तु सर्वाः पिहिता दुरत्यया बृहत्कपाटाय सकीलशृङ्खलैः। ताः कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्दत् यथा तमोरवेः ववर्षपर्जन्य उपांशुगर्जितः शेषोन्नगाद्वारि निवारयन् भणैः। मघो निवर्षत्य सकृद्यमानुजा गम्भीरतो यौघजो वोर्मिभेनिलां भयानकावर्त्य शदाकुला नदी मार्गं ददो सिन्धुरिव श्रियः पदेः। मघो निवर्षत्य सकृद्यमानुजा गम्भीरतो यौघजवोर्मिभेनिला भयानकावर्त्य शताकुला नदी मार्गं ददो सिन्धुरिव श्रियः पतेः। नन्दव्रजं शौरिरुपेत्य तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुतं यशोदाशयने निधाय तत्सुधामुपादाय पुनर्गृहानगात्। देवक्याशयनेऽन्यस्य वसुदेवो दधारिकां प्रतिमुच्य पदोर्लोहमस्ते पूर्ववदावृतः। यशोदानन्दपत्नी च जातं परमबुध्यता न तल्लिङ्गं परिश्रान्ता निद्रयापगतस्मृतिः। हरि ओं तत्सत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः।